सखा चेति रहस्यं हेतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वत कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्री भगवान उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरो पृशन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्म संस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वितरागभयक्रोधा मन्मया मामुपाश्रिता बहवो ज्ञानतपसा पूता मद्भावमागता ये यथा मां प्रपद्यन्ते तस्तथैव भजाम्यहम्। मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धि यजन्त इह देवता। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मामेऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मेव तस्मात् मम पूर्वे पूर्वतरं कृतं। किं कर्मेति कवयोऽप्यत्र मोहिताः तते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्। कर्मण्योऽपि बोद्धव्यं च विकर्मण अकर्मणस्य बोद्धव्यं गहना कर्मणो गति। कर्मण्यो कर्मैः पश्येत् अकर्मणि च कर्मैः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्न कर्मकृत्। यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिता ज्ञानाग्निः दग्धकर्माणि तमाहुः पण्डितान् बुधा। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्योऽपि प्रवृत्तोऽपि नैव किञ्चित् करोति सः। अस्तु। પેલા દેખો જોરદાર તાળીઓના ગડગડાટથી ઉદાવો નાનકડી ઉંમરની દીકરીને, કારણ કે આવડી ઉંમરે ભાગવત ગીતાના આટલા શ્લોક અને અધ્યાય યાદ રાખો ને એ બહુ મુશ્કેલ કહેવાય. આની પાછળ આની મહેનત તો છે જ, પણ સાથે સાથે એના માતા પિતાને પણ સાહેબ જોરદાર તાળીઓથી ઉદાવો, કારણ કે આને જેટલી મહેનત કરી હોય ને એથી ડબલ મહેનત એના મમ્મી પપ્પાએ કરેલી હોય. અને આ દીકરીને સન્માનિત કરવા માટે વિનંતી કરીશ ગૌતમભાઈ અશોકભાઈ વારદોરિયાને કે તેઓ ભક્તિ મિતેશભાઈ વારદોરિયાને ઇનામ આપીને પ્રોત્સાહિત કરશે. ઝડપથી આવજો ગૌતમભાઈ. ગૌતમભાઈને વિનંતી છે કે આ દીકરીને ઇનામ આપીને પ્રોત્સાહિત કરે. તાળીઓના ગડગડાટ સાથે વધાવો ફરી એક વખત. ત્યારબાદ ફરી પાછો આપણે